केन्द्रीय गृहमंत्री अमित शाह अहमदाबाद नगरे स्मार्ट इति कुशलो विद्यालयानान् उद्घाटयिष्यति। अहमदाबाद नगर निगमेन रचिताः कुशल विद्यालयाः। गृहमंत्री अमित शाह अद्य गुजराते 38 राष्ट्रीय खेलायोजने ऑल इंडिया प्रेजेंट ड्यूटी मीट चेति त्रिषु प्रमुख कार्यक्रमेषु भविष्यति सम्मिलितः। केन्द्रीय गृहमंत्री अमित शाह अद्य गुजरातस्य अहमदाबादे 38 राष्ट्रीय खेलायोजनस्य शुभंकरस्य गीतस्य च करिष्यति अनावरणम्। 38 गुजरात राष्ट्रीय खेलायोजनं सितंबर 27तः अक्टूबर 10 यावत् आयोजयिष्यते। केन्द्र सर्वकारस्य विज्ञान प्रौद्योगिकीय विभागेन लद्दाख मध्ये रात्रि अभयाकाश इत्याख्या एका नूतना योजना प्रारप्स्यते। ध्येयमस्ति यत् एतत् लद्दाखे स्थापितं भारतस्य प्रथमं नाइट स्काई सेंचुरी इति प्रथमम् आकाशीय अभयारण्यं भविष्यति। एतदर्थं त्रिपक्षीयं साहमत्यम् अस्ति जातम्। पाकिस्तान देशे महातोयप्लवेन मृतकानां संख्या समेध्य 1200तः अपि अधिका जाता। तोयप्लव प्रभावित पाकिस्तानेन अन्ताराष्ट्रीय समुदायः अध्यर्थितः तत्काल सहायतार्थम्। एशिया चषकीय क्रिकेट श्रृंखलायाः सुपर कोर इति श्रेण्याः स्पर्धायाम् अद्य भारतस्य द्वन्द्वं पाकिस्तानेन साकं भविष्यति। तत्रैव गतरात्रौ सर्जाह क्रीडाङ्गणे सुपर 4 इति वर्गस्य प्रथमे द्वन्द्वे श्रीलङ्कादलेन अफगानिस्तानदलं 4 क्रीडकैः पराजितम्। अभिवादये, अहमस्मि सुनीलः जोशी। अत्र भवतीनां स्वागतं डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। केन्द्रीय गृहमंत्री अमित शाह अद्य गुजराते त्रिषु प्रमुख कार्यक्रमेषु सम्मिलितः भविष्यति। एकदिवसीय गुजरात यात्रा प्रसंगे गृहमंत्री अमित शाह गुजरातस्य अहमदाबादे कार्यक्रमत्रये भागं भजिष्यति। यात्रायाः आरम्भः अहमदाबाद नगर निगमस्य स्मार्ट इति कुशल विद्यालयानाम् उद्घाटनपूर्वकं भविष्यति। एतस्य अनन्तरं गृहमंत्री अमित शाह ऑल इंडिया प्रेजेंट ड्यूटी मीट इत्याख्ये कार्यक्रमे अपि सम्मिलितः भविष्यति। गृहमंत्री अमित शाह 38 राष्ट्रीय खेलायोजनस्य कर्टन रेजर इति कार्यक्रमे एकादश खेलमहाकुम्भस्य समापन समारोहे सायं प्रायः 7 कांकार्यायाः ट्रांस्टेडिया मध्ये भागं ग्रहीष्यति। ध्येयमस्ति यत् 38 गुजरात राष्ट्रीय खेलायोजनं सितंबर 27तः अक्टूबर 10 यावत् आयोजयिष्यते। राष्ट्रीय खेलायोजनस्य उद्घाटन समारोहः मोटेरायाः नरेन्द्र मोदी स्टेडियम मध्ये भविष्यति। गुजरातस्य मुख्यमंत्री भूपेन्द्र पटेलः, केन्द्रीय युव कार्यक्रमस्य खेल मंत्री च अनुराग ठाकुरः अपि एतस्मिन् कार्यक्रमे सम्मिलितो भविष्यतः। केन्द्र सर्वकारस्य विज्ञान प्रौद्योगिकीय विभागेन लद्दाख मध्ये रात्रि अभयाकाश इत्याख्या एका नूतना योजना प्रारप्स्यते। एषा परियोजना आगामी 3 मासेषु सम्पूर्णताम् एष्यति। प्रस्ताविता अभयाकाश योजना लद्दाखस्य हानले क्षेत्रे निर्मास्यते। अथ च एषा योजना चुंगथांग अभयारण्यस्य अन्तर्गतं भविष्यति। अनया योजनया भारते खगोलीय पर्यटन क्षेत्रे वृद्धिः भविष्यति। एतत् क्षेत्रं विश्वस्य सर्वाधिकतुङ्गस्थानेषु विशिष्टं वर्तते। एतेषु क्षेत्रेषु पर्यटकाः प्रकाशीय इन्फ्रारेड गामा दूरवीक्षण यंत्र माध्यमेन नक्षत्र दर्शनस्य रोमांचस्य अनुभवं कर्तुं शक्ष्यन्ति। विज्ञान प्रौद्योगिकी मंत्री डॉक्टर जितेन्द्र सिंह उक्तवान् यत् रात्रि अभयाकाश योजनायाः कृते लद्दाख प्रशासनस्य लद्दाख स्वायत्तशासी पर्वतीय परिषदः भारतीय खगोल भौतिकीय संस्थानस्य च मध्ये त्रिपक्षीयं साहमत्यम् अस्ति जातम्। अमुना प्रोक्तं यत् एतत् प्रकारकैः गतिविधिभिः स्थानीय पर्यटन विज्ञान प्रौद्योगिकीय क्षेत्रस्य अध्ययनेन अर्थव्यवस्था अपि लाभान्विता भविष्यति। लद्दाख प्रशासनेन लेह मध्ये बेरी इत्याख्यानां पादपानां वाणिज्यिक
उत्पादनस्य अपि निर्णयः कृतः अस्ति। अनेन निर्णयेन शीतलजलवायुयुक्ते लेहमध्ये जायमानानां बेरीपादपानां व्यापारस्य कृते वर्धापनं प्रारप्स्यते। अत्र इदं ध्येयमस्ति यत् एतत् लद्दाखे स्थापितं भारतस्य प्रथमं नाइट स्काई सेंचुरी इति प्रथमम् आकाशीय अभयारण्यं भविष्यति। केन्द्रीय गृहमन्त्री अमित शाह गतदिने तिरुवनन्तपुरमस्य कोवलम मध्ये दक्षिणक्षेत्रीय परिषदः त्रिंशम् उपवेशनम् उद्घाटितवान्। केरलस्य मुख्यमन्त्री पिनाराई विजयन् दक्षिणस्य अन्यराज्याणां मुख्यमन्त्रिणः अण्डमान-निकोबार द्वीपसमूहस्य लक्षद्वीपस्य केन्द्रशासितप्रदेशानां प्रशासकाश्च एतस्मिन् उपवेशने भागं गृहीतवन्तः। गृहमन्त्री दक्षिणक्षेत्रीय परिषदः अध्यक्षः अस्ति, अतः अमुना परिषदः त्रिंशम् उपवेशनम् अध्यक्षितम्। अस्यां परिषदि आन्ध्रप्रदेशः, कर्णाटकं, केरलं, तमिलनाडुः, तेलङ्गाना, पुडुचेरी चेति राज्याणि सम्मिलितानि सन्ति। भारते पञ्चमिताः क्षेत्रीयपरिषदः सन्ति, यासां स्थापना 57-उत्तर-19-शततमे वर्षे 58-उत्तर-19-शततमस्य राज्यपुनारचना अधिनियमस्य अन्तर्गतं विहिता आसीत्। तदनु सायंकाले श्रीशाह नगरस्य काडाकुट्टम क्षेत्रे अनुसूचितजातिमोर्चा इत्यस्य उपवेशनस्य उद्घाटनम् अपि कृतवान्। ततश्च असौ कोवलम मध्ये भारतीय जनता पार्टी इति दलस्य प्रधानसमितेः उपवेशने अपि भागं भजितवान्। ध्येयमस्ति यत् क्षेत्रीय परिषदः उपवेशनस्य मुख्योद्देश्यः केन्द्रस्य राज्याणां च मध्ये अन्ताराज्यीय विवादानां मितः सहमतिपूर्वकं क्षेत्रीय सहयोगेन साकं च सौहार्दपूर्णपद्धत्या समाधानमस्ति। भारतं ब्रिटेनदेशं पश्चीकृत्य विश्वस्य पञ्चमी बृहत्तमी गरीयसी च अर्थव्यवस्था सञ्जाता अस्ति। ट्वीट सन्देशे वित्तमन्त्री निर्मला सीतारामन् वर्या उक्तवती यत् अन्ताराष्ट्रीय मुद्राकोषस्य अनुमानेन दृश्यते यत् भारतम् अस्मिन् वर्षे अर्थव्यवस्थायाः क्षेत्रे वार्षिकाधारे ब्रिटेन देशतः अग्रस्थानीयं जातमस्ति। एतेषाम् अनुमानानाम् आधारे अमेरिका, चीन, जापान, जर्मनी देशानां पश्चात् भारतं पञ्चमस्थानं भाजनीभूतमस्ति। सीतारामन् वर्या उक्तवती यत् एकदशकपूर्वं भारतं बृहत्तमार्थव्यवस्थासु 11 स्थाने आसीत्, ब्रिटेन देशश्च 5मे स्थाने आसीत्। मणिपुरमध्ये जनतादल यूनाइटेड इति दलस्य 5 विधायकाः प्रशासनारूढे भाजपादले सम्मिलिताः अभवन्। जनतादल यूनाइटेड इति दलस्य वरिष्ठः नेता बिहारस्य च मुख्यमन्त्री नीतीशकुमारः मणिपुरे दलस्य 5 विधायकानां दलं परिवर्त्य भाजपादले सम्मेलनं संविधानस्य भावनायाः विपरीतम् अस्ति इति प्रत्यपादयत्। श्री नीतीशकुमारः देशस्य राजनीतिकपरिदृश्यं परिवर्तयितुं सर्वाणि विपक्षदलानि अध्यार्थयत् यत् तानि 24-उत्तर-2000 निर्वाचने ऐक्यबद्धानि भवेयुः। सामाजिक संचारपटलेषु प्रथमस्य विज्ञानविषय संवलितस्य संस्कृतवृत्ताङ्कन चलचित्रस्य प्राक्प्रचार दृश्याङ्कनानि जनैः अतितरां श्लाघ्यन्ते। एतत् वृत्ताङ्कन चलचित्रं यानम् इति नामधेयं 45 निमेषात्मकं च अस्ति। एतस्मिन् वृत्ताङ्कन चलचित्रे भारतस्य प्रथममङ्गलाभियानस्य विवरणं प्रस्तुतमस्ति। भारतीयान्तरिक्षानुसन्धानसङ्घटनस्य पूर्वाध्यक्षेण पद्मभूषण विभूषितेन डॉक्टर के राधाकृष्णन् वर्येण विरचिते माय ओडिसी इति पुस्तके आधृतम् अस्ति चलचित्रम् एतत्। अस्य आलेखनं निर्देशनं च संस्कृतजगति राष्ट्रियचलचित्रपुरस्कारभाजनीभूतेन प्रियमानसम् इति चलच्चित्रकारेण विनोद मंकरा इत्यनेन अस्ति विहितम्। पाकिस्तान देशे महातोयप्लवेन मृतकानां संख्या समेध्य 1200तः अपि अधिका जाता। तोयप्लव प्रभावित पाकिस्तानेन अन्ताराष्ट्रीय समुदायः अध्यर्थितः तत्काल सहायतार्थम्। तोयप्लवेन 3.5 कोटि प्रायाः जनाः विस्थापिताः सूच्यन्ते। तत्रैव विगत 24 होरासु तोयप्लव कारणेन 57 जनाः
मृताः सन्ति। तोयप्लवप्रभावितक्षेत्रेषु रक्षोद्धारकार्याणि सजवं विधीयन्ते। एशिया चषकीय क्रिकेट श्रृंखलायाः सुपर 4 इति श्रेण्याः स्पर्धायाम् अद्य भारतस्य द्वन्द्वं पाकिस्तानेन साकं भविष्यति। एतद्द्वन्द्वं ग्रुप ए इति समूहे अद्य दुबई क्रीडाङ्गणे भविष्यति। एषा स्पर्धा भारतीय समयानुसारेण सायं 7:30 क्रीडिष्यते। भारतीय दलं विजयस्य इच्छया क्रीडाङ्गणे क्रीडार्थम् अवतरिष्यति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।